सर्वेभ्यः परमां शान्तिम् आनन्दं सुखमर्पये देवोऽयं साधनं मुक्ते न भोगमात्र साधनं दुर्लभो नश्वरश्चायं वारं वारं न लभ्यते लौकिकव्यवहारस्तु देहनिर्वाहेतुक देव स परमं लक्ष्यम् अस्य मनुष्यजन्मनः नाशाय सर्वदोषाणां ब्रह्मस्फटिकेराप्ते कर्तुं भगतो भक्तिम् अस्य देहस्य लम्बनं सर्वमिदं हि सत्सङ्गः लभ्यते निश्चितं धने अतस्य देव सत्सङ्गः करणीयो मोक्षभिः सत्सङ्गः स्थापितः तस्मात् दिव्योऽयं परब्रह्मणः स्वामिनारायणेन साक्षादेवावतीरे च तत्सङ्गस्य विज्ञानं मोक्षूणां भयेदिति शस्त्रं सत्सङ्गदीक्षेति सुभाषात् विरच्यते सत्यस्य स्वद्मनः सङ्गः सत्यस्य परमात्मनः सत्यस्य च गुरुसङ्गः सत्यत्राणं तथैव च विज्ञातव्यमिदं सत्यं सत्सङ्गस्य लक्ष्यं कुर्वन्नेवं विदं दिव्यं सत्सङ्गं सात्वके जना दीक्षेति दृढसङ्कल्पः सत्रोत्तरं निश्चयोचल सम्यक् समर्पणं प्रीत्या निष्ठावृतं रुदाश्रयः। અઢી 3 વર્ષની ઉંમર છે ભક્તો, હજી વાંચતા નથી આવડતું. સંસ્કૃતના શ્લોક પાકા કરીને કંઠસ્થ